अस्य श्रीमहालक्ष्मीसहस्रनामस्तोत्रमहामन्त्रस्य श्रीमहाविष्णुर्भगवान् ऋषिः अनुष्टुप्छन्दः महालक्ष्मीः देवता श्रीम् बीजम् ह्रीम् शक्तिः ह्रैम् कीलकम् मम सर्व पीडा परिहारार्थम् सर्व दुःखदुरित दारिद्र्यविनाशार्थम् सर्वाभीष्टसिद्ध्यर्थञ्च श्रीमहालक्ष्मीप्रसाद सिद्ध्यर्थे जपे विनियोगः ध्यानम् पद्मानने पद्मकरे सर्वलोकैकपूजिते सान्निध्यम् कुरु मे चित्ते विष्णुमक्षस्थलस्थिते भगवद् दक्षिणे पार्श्वे श्रियं देवीम् अवस्थिताम् ईश्वरीं सर्वभूतानां जननीं सर्व देहिनाम् चारुस्मितां चारुदतिं चारु नेत्राण न भ्रुवम् शुकबोलां सुगन्नाग्र न्यस्त मौक्तिककुण्डलाम् सुकेषां अलकाग्रैरलिनिभैः अलङ्कृतमुखाम्बुजाम् रसत् कनक पीन सुन्दर कन्दराम् निष्ककण्ठीस्तनालम्बि मुक्ता हार विराजिता नीलकुन्दलमध्यस्त माणिक्यमगुडोज्ज्वला शुक्लमाल्याम्बरधराम् तप्त हाडगवन्दिनीम् अनन्यसुलभैतैस्त्यै गुणैः सौम्ययिताम् निजैः अनुरूपा हरेर्नित्यानपायिनी श्रीवासुदेव महिषी पुंप्रदानेश्वरेश्वरी अचिन्त्यानन्द विभवा भावा भाव विभाविनी अहम् भावात्मिका पद्मा शान्तानन्द जितात्मिका ब्रह्मभावम् गतात्यक्तभेया सर्वजगन्मयी षड्गुण्यपूर्णात्रयन्तरूपात्मानभकामिनी एकयोग्या शून्यभावा कृतिस्तेजप्रभाविनी भावक भावात्मा भाव्या कामदुकात्मा कामदुःखात्मभू भावा का भावमयि काम दिव्या वेद्य भेदग पावनी जगत्कुटुम्बिन्यखिला धारा काम विजृम्भिणी पञ्चकृत्य गरी पञ्च वल्लभा भावा भावानुगा सर्वसम्मदा आत्मो बगूहिनी अमृतचारिणी सौम्या सौम्य रूपा व्यवस्थिता आद्यन्तरहिता देवी भव भाव्य महाविभूतिः समताम् गता ज्योतिर्गणेश्वरी सर्वकार्यकरी धर्म स्वभावात्मा कृतस्थिता आज्ञा समविभक्ताङ्गी ज्ञानानन्द क्रियामयी स्वातन्त्र्यरूपा देवोरस्थिता दद्धर्म धर्मिणी सर्वभूतेश्वरी सर्वभूतमातात्ममोहिनी सर्वाङ्ग सुन्दरी सर्वव्यापिनी प्राप्तयोगिनी विमुक्तिदायिनी भक्तगम्या संसारधारिणी धर्मार्थवादिनी व्योम निलया व्योम विग्रहा पञ्च व्योम पति रक्ष व्यावृत्ति प्राप्य पूरिणि आनन्दरूपा सर्वाप्तिशालिनी शक्तिनायिका हिरण्यवर्णा हैरण्य प्रागारा हेममालिनी प्रस्फुरस्था भद्रहोमा वेशिनी रजतस्रजा स्वाज्ञा कार्यमला नित्य सुरभिर्व्योमचारिणी योगक्षेमवहा सर्व सुलभे च क्रियात्मिका महासमूहा निहिर प्ररोहा वेद गोचरा ब्रह्म संहिता सुगुणोत्तरा प्रज्ञा परिमितात्मानुरूपा सत्योपयार्जिता मनोज्ञेया ज्ञान नित्यमुक्तात्मसेविनी कर्तृशक्तिः सुगहना भोक्तृशक्तिर्गुणप्रिया ज्ञानशक्तिरनौ परशक्तिर्निरामया अकलङ्गा महाशक्तिर् विकासिनी महामाया महानन्दा ब्रह्मनीतिर्निराश्रया एकस्वरूपा त्रिविधा संज्ञातीता निरञ्जना आत्मशक्ता नित्यशुचिः निर्विकल्पा सुगोचिता नित्यशान्ता निस्तरङ्गा निर्भिन्ना सर्वभेदिनी भेदिनी असङ्गीर्णा अभिधेयात्मा निषेध्या सर्व निष्कामना सर्वरसा अवेद्या सर्वार्थसाधिनी अनिर्देश्या अपरिमिता निर्विकारा त्रिलक्षणा अभयङ्करी स्त्रीस्वरूपा अव्यक्ता सदा सदा कृतिः अप्रदर्ख्या प्रतिहता नियन्त्री यन्त्रवाहिनी हार्दमूर्तिर्ममूर्तिः अव्यक्ता विश्वगोपिनी वर्तमाना अनवद्याङ्गी निरवद्या त्रिवर्गता अप्रमेया अमृत दुःखा कूढस्थापुलनन्दिनी अविगीता तन्द्रसिद्धा योगसिद्धा मरेश्वरी विश्वसूतिः तर्पयन्ति नित्यतृप्ता महौषधिः सप्ताद्यया सप्त कृतज्ञा कृतलक्षणा त्रिवर्धिनी त्रिलोकस्ता पूर्भुवस्वरयो निजा अग्राह्याग्राहिकानन्दाह्वया सर्वाधिसायिनी व्योम पद्मा कृतधुरा पूर्णकामा महेश्वरी वाचिका लक्ष्यमाणा लक्षयन्ति जगज्येष्ठा सुभावः जगत्प्रतिष्ठा भुवना भर्त्री कूटा प्रभाविनी क्रियायोगा त्रिकामूर्ति हृदब्जस्तामणुक्रमा परमज्ञौ प्रथमजा परमात्ता जगन्निधिः आत्मा तुल्यस्वरूपा समलक्षणा तुल्यवृत्ता समवयाः मोदमाना खगध्वजा तुल्यश्रेष्ठा तुल्यशीला वरदा कामरूपिणी समग्रलक्षणानन्दा तुल्यभूतिः सनादना महर्दिः सत्यसङ्कल्पा भूमिजा परमेश्वरी जगन्माता सूत्रवती भूतधात्री यशस्विनी महाभिलाक्षा सावित्री प्रधाना सर्वभासिनी नानावू सर्वज्ञा पुण्यकीर्तना भूदाश्रया ऋषि अशोका स्वाङ्गी वाहिका ब्रह्माद्विका पुण्यजनि सत्यकामा समाधिभूः। भू हिरण्य गम्भीरा गोधूली कमलासना जितक्रोधा कुमुदिनी वैजयन्ती मनोजवा धनलक्ष्मी स्वस्तिकरी करी राज्य महासती जय मघोनी माधव प्रिया पद्मगर्भा वेदवती विविक्ता परमेष्टिनी सुवर्णविन्धुर्महति महायोगि प्रिया नगा पत्ने स्थिता वेदमयी कुमुदा जयवाहिनी। वाहिनी निर्मिता ज्योतिर्नियतिर्विवितोत्सवा रुद्रवन्द्या सिन्धुमदी वेद मधुव्रता विश्वम्भया हैमवती विहारिणी अनुकूला यज्ञवती शतकोटिः सुपेशला धर्मोदया धर्मसेवा सुकुमारी सभावती भीमा ब्रह्मस्तुता मध्यप्रभा देवः श्रीवन्दिता देव भोग्या महाभागा प्रतिज्ञा पूर्णशेवतिः सुवर्णा रुचिर प्रज्ञा भोगिनी भोगदायिनी वसु वधूः गायत्री कमलोद्भवा विद्यत्प्रिया पद्मचिन्ना वरिष्ठा कमलेक्षणा पद्मप्रिया सुप्रसन्ना प्रमोदा प्रिय पार्श्वगा विश्वभूषा गान्धिमती कृष्णा वीणारवोत्सुका रोचिष्ठलि सुप्रकाशा शोभमाना विहङ्गमा देवाङ्गस्ता परिणतिः कामवस्सा महामतिः इल्लोत्पल नाभा अतिशमनी वरवर्णिनी स्वनिष्ठा पद्मनिलया सद्गतिः पद्मगन्धिनी पद्मवर्णा कामयोनिः चण्डिका चारु गोपना रति स्नुषा पद्मधरा पूज्या त्रैलोक्य नित्यकन्या बिन्धुमालिनी अक्षया सर्वगन्धिनी गन्धात्मिका सुरसिका दीप्तमूर्तिः सुमध्यमा पृदुश्रोणी सौम्यमुखी सुभगाविष्टर स्मिता न चारुगतिः निम्ननाभिर्महास्तनी स्निग्धवेणी भगवती सुकान्ता वामलोचना पल्लवाङ्ग्रिः पद्ममनाः पद्मबोधा महात्सराः सरस्वती चारुहासा शुभदृष्टिः कुद्मिनी कम्बुग्रीवा सुजघना रक्तपाणि मन्दगमना चतुर्भुजा शुभरेखा रेखा विलास ब्रूः शुभवाणी कलावती ऋजुना सा कलरवा वरारोहा दलोदरी सन्ध्या बिम्बाधरा पूर्वभाषिणी श्रीसमाह्वया इक्षुषा वा सुमशरा दिव्य भूषा मनोहरा वासवी पाण्डरच्छद्रा प्रभोरुस्तिलोत्तमा श्रीमन्दिनी प्राणशक्तिलिषण्य सुधारिणी भद्रा जया वहा कुटिलालका चित्राम्बरा चित्रगन्धा रत्नमौलि समुज्ज्वला दिव्यायुधा दिव्यमाल्या विशाखा चित्रवाहना अम्बिका सिन्धु तनया निःश्रेणी सुमहासिनी सामप्रिया नवमृही सर्वसेव्या वराङ्गना गन्धद्वारा दुरादर्शा नित्यपुष्टा करीषिणी देवजुष्टा दिव्यवर्णा दिव्यगन्धा स्वगर्दमा अनन्तरूपानन्दस्ता सर्वदानन्दसङ्कमा यिज्ञासिनी महावृष्टिः सर्वपूज्यावषट्क्रिया योगप्रिया वियन्नाभिः आनन्दस्य अतीन्द्रिया योगि सेव्या सत्यरथा योग माया पुरातनी सर्वेश्वरी सुतरुणी चरण्या धर्म देवता सुधरा संवृत ज्योतिः योगिनी योग सिद्धिता सृष्टिशक्तिः द्योतमान हूता मङ्गल देवता संहार शक्तिः प्रबला निरुपाधि परावरा ऊर्धारिणी तारयन्ति शाश्वती समितिञ्जया महाश्री अजहत् योग श्री सिद्धिसाधनी पुण्यश्री पुण्यनिलया ब्रह्म श्री ब्राह्मण प्रिया राज राजकलिता भलश्री स्वर्गदायिनी देवश्रीः अद्भुतकथा वेद श्रीः श्रुतिमार्गिणि दमोपहाव्ययनिधिः लक्ष्मणा हृदयङ्गमा मृत सञ्जीविनी शुभ्रा सर्वदो मुखी सर्वोत्तमा मित्रविन्दा मैथिली प्रियदर्शना सत्यभामा वेद वेद्या सीता प्रणत भोषिणी मूल प्रकृतिरी साना शिवता दीप प्रदीपिनी अभिप्रिया स्वैरवृत्ति रुक्मिणी सर्वसाक्षिणि द्वाधारिणी परगतिः भवा भव अन्तर्वर्तिर्महामुद्रा विष्णुदुर्गा महाबला मदयन्ती लोकधारिण्य दृश्या सर्वनिष्कृतिः देवसेना आत्मफलता वसुदा मुख्यमातृका क्षीरधारा कृतमयी जुपति यज्ञदक्षिणा योगनिद्रा योगरता ब्रह्मचर्या सुरद्यया सिंह महादुर्गा जयन्ती खगवाहिनी जगत्प्रिया विरूपाक्षी, स्वर्णा क्रूरपिणी कात्यायनी कालरात्रिः निशिदृष्टा करालिका त्रिशूलिनी कट्खधरा महाकाली इन्द्रमालिनी एकवीरा भद्रकाली सौनन्दी मुल्लसद्गदा नारायणी जगत्पूरिम् युर्वरा द्रिगिणप्रसू यज्ञकामाले लिहाना तीर्थगर्वोग्र विक्रमा करुत् मधुदयातिग्र वाराही मातृभीषिणी अश्वक्रान्ता रथक्रान्ता वैरोचनी नारसिंहि जीमुता शुभदीक्षणा दीक्षाविधा विश्वशक्तिः निजशक्तिः सुदर्शिनी प्रतिदीर्घगति वन्य कलिनाशिनी अयोध्या अच्छिन्न सन्ताना महारत्ना सुखावः राजति अर्क प्रतिभा विनयित्री महासना अमृतस्यन्दिनी सीमा यज्ञगर्भा समीक्षणा आभूदिः ऋह्यजुःसामघोषा आराम वधूत्सुका सोम पा कमलार्चिता योगरूढिः स्वार्थजुष्टा वक्निवर्णाजिता सुरा यज्ञविद्या गुह्यविद्या अध्यात्मविद्या कृतागमा आभ्यायिनी कलातीता सुमित्रा परभक्तिता काङ्क्षमाणा महामाया कोलगामामरावती सुवीर्या दुःस्वप्नहरा देवकी वसुदेवता सौदामिनी मेघरधा रुत्थिता दैत्यमर्दिनी श्रेयस्करी चित्रलीला एकायनी रत्नपादुका मनस्यमाना तुलसीरोगनासिन्युरुप्रदा तेजस्विनी सुखोज्ज्वला मन्दरेखा अमृतासिनी ब्रह्मिष्टा वक्नि गुणाध्यया कादम्बरी ब्रह्मरधा विधात्री उज्ज्वलहस्तिका अक्षोभ्या सर्वदो भद्रा वयस्या स्वस्ति दक्षिणा सहस्रा ज्ञानमाता अक्षवर्धिनी प्रत्यग्वरा वारणवती अनसूया कुण्डलिनी भव्या मृत्युञ्जया द्रासहरा निर्भया सत्रुसुतिनी एकाक्षरा सुपुरन्दरी सुरपक्षा वरातुला सकृद्विभासा प्रद्युम्ना हरिभद्रा दुरन्धरा बिल्वप्रिया वनी चक्रहृदय कम्बुतीर्थगा सर्वमन्त्रात्मिका विद्युत् यशोदा सर्वरञ्जिनी ध्वजच्चत्राश्रया भूमिः वैष्णवी सद्गुणोज्ज्वला सुषेणालोकविधिरा कामसूर्जगदादिभूः वेदान्तयो निर्जिज्ञासा मनीषा समदर्शिनी सहस्रशक्तिरा वृत्तिः सुस्थिर श्रेयसान्निधिः रोहिणी रेवती चन्द्र भद्रमोदिनी आर्या गव्यप्रिया विश्वभाविनी सुविभाविनी सुप्रदृश्या कामचारिण्य ललन्तिका मोक्षलक्ष्मीर्जगद्योगिर्व्योमलक्ष्मी सुदुर्लभा भास्करी पुण्यगेहस्ता मनोज्ञा विभवप्रदा लोकस्वामिन्नच्युदा पुष्कला जगता कृतिः विचित्र हरिणी कान्ता वाहिनी पूरवाविनी प्राणिनि प्राणदा विश्वा विश्वब्रह्माण्डवासिनी सम्पूर्णा परमोत्साहा श्रीपति श्रीमति श्रुतिः श्रयन्ति श्रयमाणाक्ष्मा विश्वरूपा प्रसादिनी हर्षिणि प्रथमा सर्वा विशाला कामवर्षिणि सुप्रतिगा का प्रश्रीमती निवृत्तिर्विलिता परा सुयज्ञा मधुरा श्रीधा देवरातिर्महामनाः स्थूला सर्वा कृतिः सूक्ष्मा निम्न गर्भा तमोऽनुता तुष्टिर्वागीश्वरी पुष्टिः सर्वाध्या स्वरिशोषिणी शत्यात्मिका शब्दशक्ति विशिष्टा वायुमध्यमा मध्यमा आग्भ्यक्षिकी त्रयी वार्ता दण्डनी त्रि नियामिका व्याळि द्योदा महादेव्य पराजिता कपिला पिङ्गळा स्वस्ता पलाकि घोषनन्दिनी नन्दिनी अजिताकर्षणी क्षान्तिः गरुडा गरुडासना ह्लादिन्नग्रहा नित्या ब्रह्म विद्या मही शुद्धविदा पृथ्वी सदानन्दां सुमालिनी यज्ञाश्रया ख्यादि परास्तव्या दृष्टिस्त्रिकारका सम्बोधिनी शब्दपूर्णा विजया अंशुमति कला शिवासुदिप्रिया ख्यादिः जीवयन्ति पुनर्वसुः दीक्षा भक्ता तिहा रक्षा परीक्षा यज्ञ आर्द्रा पुष्करिणी पुण्या गण्या दारिद्र्य भञ्जनी धन्या मान्या पद्मनेमिः भार्गवीवंशवर्धिनी तीक्ष्ण प्रवृत्तिः सत्कीर्तिः निधि घनाशिनी, संज्ञानिः संशया पूर्वा वनमाला वसुन्धरा पृथ्वी महोत्कडाहल्या हल्या सर्वा नित्योदितो धारा जुम्बमाणा महोदया चन्द्रकान्तोदितः सूर्य चतुरस्रा मनो जा बालाकुमारी युवतिः करुणा भक्त वत्सला सुमवीरुर्धनेश्वरी धुर्मर्षिणी सुजरिता भोता शोभा सुवत्सला यमुना अक्षोहिणी गङ्गा मन्दा गिन्यमलाशया गोदा गोदावरी चन्द्रभागा कावेर्युदन्वती सिनी वाली गुहुरागा वाराणा सिन्धु मध्यमा पूर्तिर्मायात्मिका स्फूर्तिः व्याख्या सूत्र प्रजावती वृत्तिस्ति ध्रुवा बुद्धिः त्रिगुणा गुणगत्वरा अमोघा शान्तिता सत्या ज्ञानतोत्कर्षिणी शिवा प्रकृतिर्भामिनी लोला कमला कामदुक्विधिः प्रज्ञा रामा परा सन्ध्या सुभद्रा सर्वमङ्गला नन्दा भद्रा जया रिक्ता तिरिपूर्णा काष्ठा कामेश्वरी निष्ठा काम्या रम्या सुधा स्मृतिः शङ्खिनी चक्रिणी श्यामा सामा गोत्रा रमा दिरिः शान्तिर्धान्ति सिद्धिः विराजा अत्युज्ज्वलाव्ययाः वाणी गौरीन्दिरा लक्ष्मी मेधा श्रद्धा प्रमाद्यधिः स्वधा स्वाङ्गार वसुर्विद्या धृतिः सभा शिष्टा इष्टा सुजीर्धात्री सुधा रं सौम्यजामृता शारदाम्बा समेधाद्या शुभाक्षरा रत्नावली पार्वती च धीरी केवलात्मगा यासा शुद्धि सोस्मिता का नीला राधामृतोद्मवा विभूतिर्निष्कलारम्या रक्षा सुमलाक्षमा प्राप्तिर्वा सन्धिका लेखा भूरिबीजा महाङ्गता वरदुर्या स्वधाकृर्भूः कामिनी शोकनाशिनी माया प्रीतिरसहना नर्मदा गोकुलाश्रया अर्कप्रभा रते पार्श्वनिलयेन्दुप्रभाद्भुधा श्रीकृशानुप्रभा वज्रलम्बना सर्वभूमिता भोगप्रिया भोगवती भोगीन्द्रशयनाशना अश्वपूर्वा रथमध्या हस्तिनाद प्रभोगिनी सर्वलक्षण लक्षण्या सर्वलोकप्रियङ्गरी सर्वमङ्गलमाङ्गल्या दृष्टा दृष्टफलप्रदा इति श्रीलक्ष्मीसहस्रनाम स्तोत्रम् सम्पूर्णम्